समर्पयामि। ओम आरावणाकारजं निष्ठारस्य वाजिनः सुरविरामकारप्रणहायोगं यदार्जत रत्नास्त्रमयामि। वामदेवाय नमः ज्येष्ठाय नमः श्रेष्ठाय नमः रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतमनाय नमः मनान्मनाय नमः। समर्पयामि रजिस्नानान्तरं शुद्धोदकस्नानं समर्पयामि। ओम शुक्रमदिज्योतिर्देवावत्सवितोवत्पुरात्मचितेन पवित्रेण वसोस्तोर्यस्य रश्मिभिः आद्येन स्नपयामि। अघोरेभ्यो दघोरेभ्यो घोरघोरधरेभ्यः सर्वेभ्यः सर्वसर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः। आद्यस्नानं समर्पयामि। ओम शुक्रमदिज्योतिर्देवावत्सवितोवत्पुरात्मचितेन पवित्रेण वसोस्तोर्यस्य रश्मिभिः आद्यस्नानं समर्पयामि। आद्यस्नानानन्तरं मातेर्नः सौषधीः मधुनक्तवदोषधिमधुनक्पाच्छिमसुमृजः मधुद्योतस्तु नः पिता मधुना स्नापयामि। मधुमागुमस्तु सूर्यः माद्वेर्गावो भवन्तु नः तत्करुणाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। मधुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। ओम स्वादुष्पवस्वदिव्याय जन्मने स्वादुरिन्द्राय सुहवितुनाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम्भदाभ्यः स्वादुनीरस्नपयामि। ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु शिवो। स्वादुस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। ओम या फलनीर्या अफला पुष्पायाश्च पुष्पिणे बृहस्पति प्रसूतास्थानमुञ्जन्त्वगुंहसः फलोदकस्नानं समर्पयामि। फलोदकस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। आपोहिष्यामयो भवस्तानमूर्वे दधातना महेरणायते योमश्वरमोदसस्य भाजयते मनः दशदेव मातरः आपो जनयथा जनः पंचामृतस्नानं समर्पयामि। पंचामृतस्नानानन्तरे शुद्धोदकस्नानं समर्पयामि। पंचामृतस्नानानन्तरं शुद्धोदकस्नानं समर्पयामि। ओम नमो भगवते रुद्राय। ओम नमस्ते रुद्रमन्यवदोदये नमः। नमस्ते अस्तुधन्वने बाहुभ्यामुदते नमः। या दैवशिवदमा शिवं बभूवते नमः। शिवाचरव्या यादवदया नो रुद्रमृडया या ते रुद्रशिवा धनोरघोरा पापकाशिनी तया नस्तनुभाषं तमया गिरिशं दाभिजाकशी यामिषं गिरिशं दहस्ते शिवर्ष्यस्तवे शिवाङ्गिरित्रदां गुरुमाहि गुंसे पुरुषं जगत् शिवेन वदधा स्वागिरिशास्यापदामसि तथा नः सर्वमिज्जगदयक्ष्मगुं सुमना असत् अध्यगोचदधि वक्ता प्रथमो दैव्यो विशत् अहीगस्य सर्वाण्यम्भयन् सर्वाश्च यातु धान्यान् असौ यस्ताम्रो अरुणवतमप्रस्तु मङ्गलः हे देवागुं रुद्राभ्यो दिक्षस्विता सहस्रशो वैशाखुं हेडयीमहे असंख्योपसर्पति नीलग्रीवा विलोहितः उदयनं गोपादृशन्नदृशन्नुदार्यः उदयनं विश्वभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अधो ये अस्य सत्पानोऽहं देव्यो करन्नमः प्रमुञ्च तन्वनस्त्वमुभयोराग्नियोढ्याम् यास्तते हस्तैनवः पराता भगवो वपा अवदत्य धनुष्वगुं सहस्राक्षशतेषु ते निशीर्य शर्याणां मुखाशिवानः सुमना भव विद्यन्तर्कवर्जिना विशर्य वानवागं मुदा अनेधन्न
अस्येषव आपुरस्य ऋषङ्गति या देहे दर्वेणष्टमहस्ते बभूवदेदनः तयास्मान् विश्वदस्वमयक्ष्मया परिभुजा नमस्ते अस्वायुधाय नाददाय दृष्णवे उवाभ्यामुदते नमो बाहुभ्यां तव धन्वने परिजे धन्वनो हेतिरस्मान् रुणक्तु विश्वतः अथो यैषदस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय रुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पदये नमो नमो वृक्षेभ्यो हरिकेशेभ्यो पशूनां पदये नमो नमो सस्यञ्जराय श्रीमते पदीनां पदये नमो नमो बब्लुषाय विव्याधिनेन्द्राणां पदये नमो नमो हरिकेशाय पवीतिने पुष्टानां पदये नमो नमो भवस्य हेत्यै जगदां पदये नमो नमो रुद्राय तथा विने क्षेत्राणां पदये नमो नमः सूताय हन्त्याय वनानां पदये नमो नमो रोहिताय स्तपदये वृक्षाणां पदये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पदये नमो नमो भवन्तये वारिवस्कृताय औषधीनां पदये नमो नमः उच्चैर्घोषाय क्रन्दय देवतीनां पदये नमो नमः कृष्णवीताय धावते सत्वनां पदये नमः नमः सहमानाय निर्व्याधिनाभ्याधिनीनां पदये नमो नमः कवुभाय निषङ्गिने सेनानां पदये नमो नमो निषङ्गिनमदे तस्कराणां पदये नमो नमो पञ्चदे परिवञ्चदे स्थायूनां पदये नमो नमो निचेरवे परिचराय रण्यानां पदये नमो नमः श्रुकाविभ्यो दिहागुं सद्यो मुष्टदां पदये नमो नमो सिमद्यो नक्तञ्जरद्यप्रकुन्दानां पदये नमो नमः उष्णीजने गिरिचराय कुलुन्दानां पदये नमो नमः शिवमद्योदन्वामिभ्यश्च वो नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो ऋषुभ्यश्च वो नमो नमो यस्यभ्यो विद्यस्यश्च वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः शिष्टभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमो अश्वेभ्यो अश्वपतिभ्यश्च वो नमः नमः व्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नमः भुवनाभ्यस्त्रुवं मदेभ्यश्च वो नमो नमो वृषेभ्यो वृषपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्यारुल्लभेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः यत्रभ्यश्च वो नमो नमः सक्ष्भ्यो रथकारेभ्यश्च वो नमो नमः कुलारेभ्यः कर्मारेभ्यश्च वो नमो नमः पुण्यश्चेभ्यो निजादिनेभ्यश्च वो नमो नमः इजवस्य धन्वकृभ्यश्च वो नमो नमो मृगयुभ्यश्च वो नमो नमः सभ्यश्च पदिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च निधिकण्ठाय च नमः कपर्दिने च व्युत्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च दिविभिष्टाय च नमो मेरुत्तमाय तेनुमते च नमो ह्रस्वाय च वामनाय च नमो बृहते च परिधीयते च नमो वृद्धाय च संवृत्मने च नमो आश्रियाय च प्रथमाय च नमः आचवे च निराय च नमः शीघ्रियाय च रीत्याय च नमो ऊर्ध्याय च वस्पन्याय च नमः स्रोतस्याय च दीर्घ्याय च
नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च पकल्पाय च नमो जगन्याय च बुद्धयाय च नमः शोभ्याय च प्रवितर्याय च नमो याम्याय च क्षेम्याय च नमः पूर्वर्याय च कल्याय च नमः श्लोक्याय च अवसान्याय च नमो वन्याय च लक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च आशुषेणाय च सुरताय च नमः शूराय च वपिन्दते च नमो वर्मिणे च वरोधिने च नमः बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दव्याय च हरण्याय च नमो धृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने च श्रुतिमते च नमस्तीक्ष्णे च वेचायुधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पत्याय च नमः काट्याय च ईप्याय च नमः सूर्याय च तदस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्षाय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वासुपाय च नमस्वामाय च रुद्राय च नमः साम्राय च अरुणाय च नमः चण्डाय च वसुमतये च नमः उग्राय च भीमाय च नमो अग्रे वदाय च दूरे वदाय च नमो हन्ते च हनीयवे च नमो वृद्धेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवाय च नमः वीर्याय च भूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आचार्याय च लाभ्याय च नमः शक्याय च तेज्याय च नमः शिगत्याय च प्रभाभ्याय च नमः हिरण्याय च प्रवध्याय च नमः किकुंशलाय च क्षयनाय च नमः कपर्दिने च पुलस्तये च नमो गोष्ठ्याय च दृक्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च गक्परेष्ठाय च नमो हृदयाय च निवेश्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरिद्याय च नमो लोप्याय चोलप्याय च नमः ऊर्व्याय च सूर्व्याय च नमः पर्ण्याय च पर्णशद्याय च गुरमाणाय च विघ्नते च नमः हिरदे च प्रक्षिरते च नमो वक्किरिकेभ्यो देवानागं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नमः आनिर्हतेभ्यो नमः आमीवत्केभ्यः द्रावे अन्नसस्पदे दरिद्रं नीललोहिता येषां पुरुषाणामेषां पशूनां माभेर्मा रोमो येषां किञ्चनाममसु यादे रुद्रशिवातनो शिवा विश्वाहवेशयी शिवा रुद्रस्य भेषजे तया नो प्रदीपते यमागं रुद्राय तपसे कवर्धिने क्षयद्वीराय प्रवरामहे मतिं यथा नश्यमसद्विपदे चतुष्पदे विश्वं पृष्ठं ग्रामे अस्मिन्ननातुरं मृडानो रुद्रोतनो मयस्कृते क्षयद्वीराय नमसा विधेमते यच्छञ्चयोश्च मनुरायजे पिता तदस्यामतवरुद्रप्रणीतौ मानो महान्तमुतमानो अर्पकं मानभुक्षं तमुतमानभुक्षितम् मानवदीक्षितरं मोदमातरं प्रियमानस्तनुवो रुद्ररीरिषः मानस्तोकेतनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभामितो पदीर्विश्वन्तो नमसा विधेमते आरात्ते भोग्नभुतपूरुषज्ञे क्षयद्वीराय सुम्नमस्मे ते अस्तु रक्षाजन अधिच देव प्रोग्यराजन शर्म यच्छद्विवरः सुहे श्रुतङ्गर्तशतं युवानं मृगन्न भीममुपहस्तु मुग्रम् मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निवपन्तु सेना परिणो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मदिरगायो
स्थिरामगमभ्यस्तनुष्वमेभवसोमायतनयाय मृडय मीढुष्टम शिवतम शिवो नः सुमना भव परमे वृक्ष आयुधन्निधाय कृत्तिं वसान आचर पिनाकं बिभ्रतागहि विलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रदा बाहुवो तव हेतयः तासामीशानो भगवः पराचीनामुखाकृते सहस्राणि सहस्रजो ये रुद्रा अधिभूम्याम् एषागुं सहस्रयोजने वदन्वाणि तन्मसि अस्मिन् महत्यर्णवेऽन्तरिक्षे भवादि नीलग्रीवा श्रीकण्ठा सर्वा अधक्षमाचराः नीलग्रीवा श्रीकण्ठादिवगुं रुद्रावपश्रिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासः कपर्दिनः ये अन्येषु विविध्यन्ति पात्रेषु पिबतो जनान् ये पदाम्बनिरक्षयायिलवृदायव्युदः ये तीर्थानि प्रचरन्ति स्पृहावन्तो निषङ्गिणः ये एतावन्तश्च भूयागुंसश्च दिशो रुद्राविदस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येऽन्तरिक्षे ये दिवि येषामन्नं वातावरशमिव वस्तेभ्यो दश प्राचेर्दश दक्षिणा दश प्रदेशेर्दशोदिचेर्दशोर्ध्वास्तेभ्यो नमस्ते न मृडयन्त ते यन्विष्णायश्च नोद्वेष्टितं वोजम्भे दधामि त्रयम्बकं विदामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुहरिभवन्तनां त्रयोमकेयमामृतात् यामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुहरिभवन्तनां त्रयोमकेयमामृतात् त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुहरिभवन्तनां त्रयोमकेयमामृतात् यो रुद्रो अग्नौ यो अप्सु यवोषधीष यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमवुषुः यश्विसुसन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रं नमो ऋद्देवमसुरन्दुवस्य अयं मे अस्तु भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमर्षणः एते सहस्रमयुतं पात्रा मृत्यो मर्त्याय हन्तरे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां ग्रन्थिरसि रुद्रो महाविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदाशिवो श्री उग्रामलिंगेश्वर स्वामी देवताभ्यो नमः यजमानस्य इष्टकाम्यार्थफलसिद्धिरस्तु यजमानस्य मनोवाञ्छाफलसिद्धिरस्तु यजमानस्य पुत्रस्य पुत्रिकायाः तपस्यादित्यादिनुग्रहदं पूर्णदोषपीडापरिहारसिद्धिरस्तु सर्वेषाम् अपमृत्युर्नश्यतु आयुर्वर्धनाम् श्रीगुरुभ्यो नमः हरिः ओम् अग्ना विष्णु सुदोषेमा वर्धन्तु वां गिरः न्यूनैर्वाणेभिरागतम् वाजश्च मे प्रथमश्च मे प्रयतिश्च मे प्रजलिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे सुलिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे पानश्च मे ज्ञानश्च मे सुश्च मे चित्तं च महाधीतं च मे वाक् च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोजश्च मे सहश्च आयुश्च मे जरा च आत्मा च मे तनुश्च मे शर्म च मे वर्म च मे गानि च मे स्थानि च मे परोगुंसि च मे शरीराणि च मे ज्येष्यं च आधिपत्यं च मे मन्युश्च मे भावश्च मे मश्च मे अम्बश्च मे धेमा च मे महिमा च मे वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राहुया च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वशश्च
मे कृषिश्च मे क्रीडा च मे मोदश्च मे जातं च मे जनिष्यमानं च मे सोक्तं च मे सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यं च मे सुखं च मे सुपदं च मे अर्थं च मे अनिशिं च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे च मे मयश्च मे प्रियं च मे नुकामश्च मे कामश्च मे सोमनसश्च मे भद्रं च मे श्रेयश्च मे यशश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्दा च मे धप्ता च मे क्षेमश्च मे हृदिश्च मे विश्वं च मे महश्च मे संविश्च मे ज्ञात्रं च मे सोऽश्च मे प्रसोऽश्च मे क्षीरं च मे लयश्च मर्दं च मे मृतं च मे यक्ष्मं च मे नामयश्च मे जीवातुश्च मे दीर्घायुत्वं च मे नमित्रं च मे भयं च मे शयनं च मे सोषा च मे सुदिनं च मे ऊर्ष मे सूनृता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सग्धिश्च मे सपेदिश्च मे कृषिश्च मे दृष्टिश्च मे जैत्रं च म औद्भिद्यं च मे रयश्च मे रायश्च मे पुष्टं च मे पुष्टिश्च मे विभुज मे प्रभुज मे बहुज मे भूयश्च मे पूर्णं च मे पूर्णतरं च मे क्षतिश्च मे कूयवाश्च मे अन्नं च मे क्षुश्च मे बृहयश्च मे यवाश्च मे माशाश्च मे तिलाश्च मे मुद्गाश्च मे कल्वाश्च मे गोधूमाश्च मे असुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अश्वाच मे मृत्तिकाच मे गिरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शेषञ्च मे द्रवश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च म आपश्च मे विरुदश्च म पोषतयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुच मे वसतिश्च मे कर्म च मे शक्तिश्च मे धश्च म एमश्च म इतिश्च मे गतिश्च मे अग्निश्च म इन्द्रश्च मे सोमश्च म इन्द्रश्च मे सविता च म इन्द्रश्च मे सरस्वती च म इन्द्रश्च मे भूता च म इन्द्रश्च मे बृहस्पतिश्च म इन्द्रश्च मे मित्रश्च म इन्द्रश्च मे वरुणश्च म इन्द्रश्च मे त्वष्टा च म इन्द्रश्च मे धाता च म इन्द्रश्च मे विष्णुश्च म इन्द्रश्च मे अश्विनौ च म इन्द्रश्च मे मरुतश्च म इन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च म इन्द्रश्च मे अन्तरिक्षं च म इन्द्रश्च मे द्यौश्च म इन्द्रश्च मे दिशश्च म इन्द्रश्च मे मूर्धा च म इन्द्रश्च मे प्रजापतिश्च म इन्द्रश्च मे अपुंसुश्च मे रश्मिश्च मेधाभ्यश्च मे धिपतिश्च मगुपापुंसुश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रावरुणश्च म अश्विनश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्थी च माग्रयनश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च म ऋतुग्रहाश्च मे तिग्राह्याश्च म इन्द्राग्रश्च मे वैश्वदेवश्च मे मरुद्वतीयाश्च मे माहेन्द्रश्च मे आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्यश्च मे पात्नीवतश्च मे आर्योजनश्च मे विद्मश्च मे बर्हिश्च मे वेदिश्च मे दृष्णियाश्च मे सृजश्च मे जमसाश्च मे ग्रावाणश्च मे स्वरवश्च म उपरवाश्च मे दिशवणे च मे द्रोणगर्गश्च मे वायव्यानि च मे भूतभृश्च म आधवनीयश्च म आग्नेयीर्धञ्च मे हविर्धानं च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पचताश्च मे वभृतश्च मे स्वगाकारश्च मे अग्निश्च मे कर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे श्वमेधश्च मे पृथिवी च मे दिदिश्च मे दिदिश्च मे द्यौश्च मे शक्वरीरङ्गुलयो दिशश्च मे यज्ञेन कल्पन्तां वृक्षमे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे तपश्च मे ऋतुश्च होरात्रयो ऋष्य बृहद्रदन्तरे च मे यज्ञेन कल्पेतां गर्भाश्च मे वत्साश्च मे त्रविश्च मे त्रिवीज मे दित्यवाश्च मे दित्यवहे च मे
पंचाविष्टमे पंचावीतमे त्रिवत्समे त्रिवत्साजमे तुर्यवाच्यमे तुर्योभीतमे पष्टवाच्यमे पष्टौहीतमे भुक्षातमे पचातमे मेधश्चमे रघ्वाच्यमे धेनुश्चम आयुर्यज्ञेन कल्पताम् प्राणो यज्ञेन कल्पताम् अपानो यज्ञेन कल्पताम् व्यानो यज्ञेन कल्पताम् चक्षुर्यज्ञेन कल्पताम् श्रोत्रम् यज्ञेन कल्पताम् यज्ञेन कल्पताम् यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् ओम एकादशमे दशमे पंचदशमे सप्तदशमे नवदशमे एकादशदशमे त्रयोदशदशमे पंचदशदशमे सप्तदशदशमे नवदशदशमे एकविंशतिदशमे त्रयोविंशतिदशमे पंचविंशतिदशमे सप्तविंशतिदशमे नवविंशतिदशमे एकत्रिंशतिदशमे त्रयस्त्रिंशतिदशमे चतुस्रश्चमे षोडशमे द्वादशदशमे षोडशदशमे विंशतिदशमे चतुर्विंशतिदशमे षड्विंशतिदशमे द्वात्रिंशतिदशमे षट्त्रिंशतिदशमे चत्वारिंशतिदशमे चतुश्चत्वारिंशतिदशमे अष्टाचत्वारिंशतिदशमे वाचश्च प्रसवश्चादितश्च क्रतुश्चतुर्वर्षमूर्धाचं यष्टियस्यान्त्याजनश्चादित्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडारे बहूर्मणुर्यज्ञनीर्बृहस्पतिरुक्था मदानिशगुम् तिरद्विश्वे विश्वे विश्वे देवाः सूक्तपातः पृथिवीमातर्मामाहिपुंसीर्मधुमनिष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमदिष्यामि मधुमदीं देवेभ्यो वाचमुद्यासगुं शुश्रूषेण्याम् मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोऽनुमदन्तु ॐ भद्रं कर्णे विशृणुयाम देवाः भद्रं पश्येमाक्षप्रियजत्राः स्थिरैरङ्गैः स्तुष्टुवागुं स्वस्तनोभिः दशेम देवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः पूषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति न बृहस्पतिर्दधातु ॐ शान्ति शान्ति शान्तिः शन्नो मित्रस्य वरुणः शन्नो भद्रवर्यमः शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि अहं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्भक्तारमवतु अवतु माम् ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः सहनावतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः अमृताभिषेकमस्तु कनकाभिषेकमस्तु गन्धाभिषेकमस्तु ॐ नमः शिवाय शिवाय नमः शिवाय नमः ॐ नमः शिवाय ओम विष्णुवल्लभाय नमः ओम विगानाथाय नमः ओम भक्तवत्सलाय नमः ओम शर्वाय नमः ओम श्रीकण्ठाय नमः ओम उग्राय नमः ओम कामारये नमः ओम गंगाधराय नमः ओम कालकालाय नमः ओम भीमाय नमः ओम मृगवारिणे नमः ओम कैलासवासिने नमः ओम कठोराय नमः ओम शांगाय नमः ओम भस्मोद्दोलितविग्रहाय नमः ओम सर्वमयाय नमः ओम मनीश्वराय नमः ओम परमात्मने नमः ओम हविषे नमः ओम सोमाय नमः ओम सदाशिवाय नमः ओम वीरभद्राय नमः ओम प्रजापतये नमः ओम दुर्धर्षाय नमः ओम गिरिशाय नमः ओम भुजङ्गभूषणाय नमः ओम गिरिधन्विने नमः ओम पृथ्वीवाससे नमः ओम भगवते नमः ओम मृत्युञ्जयाय नमः ओम जगद्व्यापिने नमः ओम व्योमकेशाय नमः ओम चारुविक्रमाय नमः ओम भूतपतये नमः ओम हिरबुद्ध्याय नमः ओम अष्टमूर्तये
పరమేశ్వర స్వామి దేవతాభ్యో నమః నానావిధ దివ్య పరిమళపత్ర పుష్ప అక్షిత పూజాన్ సమర్పయామి ధూపమాగ్రామయామి ఓం మనస్పత్తిన ప్రవేద్యే నానాగంధే దుమిదః ఆగ్నే సర్వదేవానాం ధూమోయం ప్రతిగృహ్యతా గణాంగం దుర్గరమేతం గంధం మనోహరం పరిణార్థం గ్రాపయామి సాధ్యం త్రివర్త సంయుక్తం మన్యనా యోజితం ప్రియం గృహాణ మంగళం దీపం త్రైలోక్యం దివిరాపః భక్త్యా దీపం ప్రయచ్ఛామి దేవాయ महाराजाय नमः अधैदं विष्णवे जरुन्निर्वपदे यज्ञो वै विष्णुः यज्ञ एवान्ततः प्रतिष्ठते श्रोत्रजुहोति विष्णवे स्वाहा यज्ञाय स्वाहा प्रतिष्ठाये